జై శ్రీరామ్. శ్రీ సీతారామాభ్యాం నమః. శ్రీమద్వాల్మీకి రామాయణము బాలకాండము 14వ సర్గము. దశరథుడు అశ్వమేధయాగమును చేయుట. అథ సంవత్సరే పూర్ణే తస్మిన్ ప్రాప్తే తురంగమే సరైవాశ్చోత్తరే తీరే రాజ్ఞో యజ్ఞోభ్యవర్తత. వృష్యశృంగం పురస్కృత్య కర్మచక్రుద్విజర్షభాః. అశ్వమేధే మహాయజ్ఞే राज्ञोऽस्य सुमहात्मनः कर्म कुर्वन्ति विधिवत् याजका वेदपारगाः. यथा विधि यथा न्यायं परिक्रामन्ति शास्त्रतः प्रवर्ग्यं शास्त्रतः कृत्वा तथैवोपसदं द्विजाः. चक्रुश्च विधिवत् सर्वम् अधिकं कर्म शास्त्रतः अभिपूज्य ततो हृष्टाः सर्वे चक्रुः यथाविधि. प्रातः सवनपूर्वाणि कर्माणि मुनिपुङ्गवाः. ऐन्द्रश्च विधिवद्धत्तो राजा चाभिष्ठुतो नघः. माध्यं दिनं च सवनं प्रावर्तत यथाक्रमं. तृतीयसवनं चैव राज्ञोऽस्य सुमहात्मनः. चक्रुस्ते शास्त्रतो दृष्ट्वा तथा ब्राह्मणपुङ्गवाः. न चाहुतमभूत् तत्र स्खलितं वापि किञ्चन. दृश्यते ब्रह्मवत् सर्वं क्षेमयुक्तं हि चक्रिरे. न ते श्वासुश्रान्तो वा क्षुधितो वापि दृश्यते. न विद्वान् ब्राह्मणस्तत्र नाशतानुचरस्तथा. ब्राह्मणा भुञ्जते नित्यं नाथवन्तश्च भुञ्जते. तापसा भुञ्जते चापि श्रमणा भुञ्जते तथा. वृद्धाश्च व्याधिताश्चैव स्त्रियो बालास्तथैव च. अनिशं भुञ्जमानानां न तृप्तिरुपलभ्यते. दीयतामन्नं वासांसि विविधानि च इति संचोदितास्तत्र तथा चक्रुरनेकशः. अन्नकूटाश्च बहवो दृश्यन्ते पर्वतोपमाः. दिवसे दिवसे तत्र सिद्धस्य विधिवत्तदा. नानादेशादनुप्राप्ताः पुरुषाः स्त्रीगणास्तथा. अन्नपानैः सुविहिताः तस्मिन् यज्ञे महात्मनः. अन्नं हि विधिवत् स्वादु प्रशंसन्ति द्विजर्षभाः. अहो तृप्ताः स्म भद्रं ते इति शुश्राव राघवः. स्वलङ्कृताश्च पुरुषा ब्राह्मणान् पर्यवेशयन्. उपासते च तानन्ये सुमृष्टमणिकुण्डलाः. कर्मान्तरे तदा विप्रा हेतुवादान् बहूनपि प्राहुस्म वाग्मिनो धीराः परस्परजिगीषया. दिवसे दिवसे तत्र संस्तरे कुशलाद्विजाः. सर्वकर्माणि चक्रुस्ते यथाशास्त्रं प्रचोदिताः. न षडङ्गव्यदत्रासीन् नाव्रतो न बहुश्रुतः. सदस्यास्तस्य वैराज्ञो नावादकुशलाद्विजाः. प्राप्ते यूपोच्छ्रये तस्मिन् षड्बैल्वाह्खादिरास्तथा. तावन्तो बिल्वसहिताः पर्णिनश्च तथा परे. श्लेषात्मकमयस्त्वेको देवदारुमयस्तथा. द्वावेव विहितौ तत्र बाहुव्यस्तपरिग्रहौ. कारिताः सर्व एवैते शास्त्रज्ञैर्यज्ञकोविदैः. शोवाद्धं तस्य यज्ञस्य काञ्चनालाङ्कृताभवन्. 21 यूपास्ते 21रत्नयः. वासोभिरेकविंशद्भिः एकैकं समलं कृताः. विन्यस्ता विधिवत् सर्वे शिल्भिभिः सुकृता दृढाः. अष्टाश्रयः सर्व एव श्लक्ष्णरूपसमन्विताः. आच्छादितास्ते वासोभिः पुष्पैर्गन्धैश्च भूषिताः. सप्तर्षयो दीप्तिमन्तो विराजन्ते यथा दिवि. इष्टकाश्च यथा न्यायं कारिताश्च प्रमाणतः. चितोऽग्निर्ब्राह्मणैस्तत्र कुशलैः शुल्बकर्मणि. सचित्यो राजसिंहस्य सञ्चितः कुशलैर्द्विजैः. गरुडो रुक्मपक्षो वै त्रिगुणोऽष्टादशात्मकः. नियुक्तास्तत्र पशवः तत्तदुद्दिश्य दैवतम्. उर्गाः पक्षिणश्चैव यथाशास्त्रं प्रचोदिताः. शामित्रे तु हयस्तत्र तथा जलचराश्च ये.
ऋत्विग्भिः सर्वमेवैतन् नियुक्तं शास्त्रतस्तदा पशूनां 300 तत्र यूपेषु नियतं तदा अश्वरत्नोत्तमं तत्र राज्ञो दशरथस्य च कौसल्या तं हयं तत्र परिचर्य समन्ततः कृपाणैर्विशशासैनं त्रिभिः परमया मुदा पतत्रिणा तदा सार्धं सुस्थितेन च चेतसा अवसद्रजनीमेकां कौसल्या धर्मकाम्यया होताद्वर्युस्तथोद्गाता हस्तेन समयोजयन् महिष्या परिवृत्या च वावाताञ्च तथा परां पतत्रिणस्तस्य वपाम् उद्धृत्य नियतेन्द्रियः ऋत्विक् परमसम्पन्नः श्रपयामास शास्त्रतः धूमगन्धं वपायास्तु जिघ्रति स्म नराधिपः यथा कालं यथा न्यायं निर्नुदन् पापमात्मनः हयस्य यानि चाङ्गानि तानि सर्वाणि ब्राह्मणाः अग्नौ प्रास्यन्ति विधिवत् समन्त्रः षोडशत्विजः प्लक्षशाखासु यज्ञानाम् अन्येषां क्रियते हविः अश्वमेधस्य यज्ञस्य वैतसो भाग इष्यते त्र्यहोश्वमेधः सङ्ख्यातः कल्पसूत्रेण ब्राह्मणैः चतुष्टोमम् अहस्तस्य प्रथमं परिकल्पितम् उक्थ्यं द्वितीयं सङ्ख्यातम् अतिरात्रं तथोत्तरं कारितास्तत्र बहवो विहिताः शास्त्रदर्शनात् ज्योतिष्टोमायुषी चैवम् अतिरात्रौ विनिर्मितौ अभिजिद्विश्वजिच्छैवम् आप्तार्यामो महाक्रतुः प्राचीं होत्रे ददौ राजा दिशं स्वकुलवर्धनः आध्वर्यवे प्रतीचीं तु ब्रह्मणे दक्षिणां दिशम् उद्गात्रे च तथोदीचीं दक्षिणैषा विनिर्मिता अश्वमेधे महायज्ञे स्वयंभूविहिते पुरा क्रतुं समाप्यतु तदा न्यायतः पुरुषर्षभः ऋत्विग्भ्यो हि ददौ राजा तां धरां क्रतुवर्धनः ऋत्विजस्त्वब्रुवन् सर्वे राजानं गतकल्मषं भवानेव महीं कृत्स्नां